ॐ हरिः ॐ श्रीमहागणाधिपतये नमः। ॐ श्रीमात्रे नमः। ॐ श्रीगुरुभ्यो नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ नमामि देवं सकलार्धदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च। ॐ श्रीमहागणाधिपतये नमः। श्रीसरस्वतीदेवताभ्यो नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु श्रीसरस्वती देवताभ्यो नमः। ॐ इति श्री अर्गळास्तोत्रमहामन्त्रपठनम्। ॐ अस्य श्री अर्गळास्तोत्रमहामन्त्रस्य विष्णुर्ऋषिः अनुष्टुप्छन्दः श्रीमहालक्ष्मीर्देवता श्रीजगदम्बा प्रीतये सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच ॐ जयत्वं देवि चामुण्डे जय भूतापहारिणि जय सर्वगते देवी कालरात्रि नमोऽस्तु ते। जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा शिवा क्षमा धात्री स्वाहा स्वधा नमोऽस्तु ते। मधुकैटभविध्वंसि विधातृवरदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि। महिषासुरनिर्नासि भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि। धूम्रनेत्रवधे देवी धर्मकामार्थदायिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि। रक्तबीजवधे देवी चण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि। निशुम्भशुम्भनिर्नासि त्रैलोक्यशुभदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि। वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि। अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि। न तेभ्यः सर्वदा भक्त्या चापर्णे दुरितापहे रूपं देहि जयं देहि यशो देहि द्विषो जहि। स्तुवद्भ्योद्भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि। चण्डिके सततं युद्धे जयन्ति पापनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि। देहि सौभाग्यमारोग्यं देहि देवि परं सुखं रूपं देहि जयं देहि यशो देहि द्विषो जहि। विधेहि देवि कल्याणं विधेहि विपुलां श्रियं रूपं देहि जयं देहि यशो देहि द्विषो जहि।
विधेहि द्विषतां नाशं विधेहि बलमुच्चकैः रूपं देहि जयं देहि यशो देहि द्विषो जहि सुरासुरशिरोरत्ननिघृष्टचरणेऽम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं च मां कुरु रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी प्रचण्डदोर्दण्डदैत्यदर्पनिषूदिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचण्डदैत्यदर्पघ्ने चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्रसंस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि कृष्णेन संस्तुते देवी शश्वद्भक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि हिमाचलसुतानाथ संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि इन्द्राणीपतिसद्भावपूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी भक्तजनोद्दामदत्तानन्दोदयेऽम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि भार्यां मनोरमां देहि मनोवृत्तानुसारिणीं रूपं देहि जयं देहि यशो देहि द्विषो जहि तारिणि दुर्गसंसारसागरस्याचलोद्भवे रूपं देहि जयं देहि यशो देहि द्विषो जहि इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः सप्तशतीं समाराध्य वरमाप्नोति दुर्लभम् इति श्रीमार्कण्डेयपुराणे अर्गलास्तोत्रपठनं सम्पूर्णम्। ॐ श्रीमात्रे नमः। ॐ दुं दुर्गायै नमः। ॐ नवदुर्गायै नमः। ॐ श्रीमहाकाल्यै नमः। ॐ श्रीमहाकाली महालक्ष्मी महासरस्वत्यै नमो नमः। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेण मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। तरुवाति ऐटम् श्री दुर्गा कवच स्तोत्रम्। हरिः ॐ। अथ श्री दुर्गा कवच स्तोत्र पठनम्। नारायण उवाच। ॐ दुर्गेति चतुर्थ्यन्तः स्वाहान्तो मे शिरोवतु। मन्त्रः षडक्षरोऽयं च भक्तानां कल्पपादपः। विचारो नास्ति वेदेषु ग्रहणेष्यमनोर्मुने। मन्त्रग्रहणमात्रेण विष्णुतुल्यो भवेन्नरः। मम वक्त्रं सदा पातु ॐ दुर्गायै नमोऽन्ततः। ॐ दुर्गे रक्षयति च कण्ठं पातु सदा मम। ॐ ह्रीं श्रीमिति मन्त्रोऽयं स्कन्धं पातु निरन्तरम्। ह्रीं श्रीं क्लीमिति पृष्ठं च पातु मे सर्वतः सदा। ह्रीं मे वक्षस्थलं पातु हस्तं श्रीमिति सन्ततम्।
श्रीं ह्रीं क्लीं पातु सर्वाङ्गं स्वप्ने जागरणे तथा प्राच्यां मां प्रकृतिः पातु वह्नौ च चण्डिका दक्षिणे भद्रकाली च नैऋत्यां च महेश्वरी वारुण्यां पातु वाराही वायव्यां सर्वमङ्गला उत्तरे वैष्णवी पातु तथैशान्यां शिवप्रिया जले स्थले चान्तरिक्षे पातु मां जगदम्बिका इति देकथितं वत्स कवचं च सुदुर्लभम् यस्मै कस्मै न दातव्यं प्रवक्तव्यं न कस्यचित् गुरुमभ्यर्च्य विधिवद्वस्त्रालङ्कारचन्दनैः कवचं धारयेद्यस्तु सोऽपि विष्णुर्न संशयः इति श्री ब्रह्मावैवर्तमहापुराणे प्रकृतिखण्डे नारदनारायणसंवादे दुर्गोपाख्याने सप्तषष्टितमोऽध्याये ब्रह्माण्डमोहनं नाम श्रीदुर्गा कवचं सम्पूर्णम्। తరువాతి భాగంలో దుర్గాదేవి యొక్క అష్టకం దుర్గాష్టకం అని చెప్పుకుంటాం. దుర్గాష్టకం ఇప్పుడు మీకు వినిపిస్తాను. అధ శ్రీ దుర్గాష్టకం పఠనం. कात्यायनी महामाये खड्गबाणधनुर्धरे खड्गधारिणि चण्डी श्रीदुर्गा देवी नमोऽस्तुते. वसुदेवसुते काली वासुदेवसहोदरी वसुन्धरश्रिये नन्दे दुर्गादेवी नमोऽस्तुते. योगनिद्रे महानिद्रे योगमाये महेश्वरी योगसिद्धिकरी शुद्धे दुर्गादेवी नमोऽस्तुते. शङ्खचक्रगदापाणि सार्गाढ्यायुधबाहवे पीताम्बरधरे धन्ये दुर्गादेवी नमोऽस्तुते. ऋग्यजुः सामाधर्वाणश्चतुः सामन्तलोकिनी ब्रह्मस्वरूपिणी ब्राह्मी दुर्गादेवी नमोऽस्तुते. वृष्णीनां कुलसम्भूते विष्णुनाथसहोदरी वृष्णिरूपधरे धन्ये दुर्गादेवी नमोऽस्तुते. सर्वज्ञे सर्वगे शर्वे सर्वेशे सर्वसाक्षिणी सर्वामृतजटाभारे दुर्गादेवी नमोऽस्तुते. अष्टबाहुमहासत्त्वे अष्टमी नवमी प्रिये अट्टहासप्रिये भद्रे दुर्गादेवी नमोऽस्तुते. दुर्गाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः सर्वकाममवाप्नोति दुर्गालोकं स गच्छति. इति श्री दुर्गाष्टकं पठनं सम्पूर्णम्.